कैम्बल् टौन् क्षेत्रम्। किमर्थम्? रक्षित उद्यानवनं द्रष्टुम्। गच्छामः। अस्तु गच्छामः। आर्य कुत्र गताः? वयं सर्वे धारावाल् क्षेत्रं कैम्बल् टौन् आगताः। तथा वा? आम्। अत्र किमस्ति? अत्र मैनंगल सन्ध्यनिका अस्ति, नुरुम्बा वनराजी अस्ति, नेपियन् जार्जस् नदी वहति, पर्वत एनन् अस्ति। तथा आम्। एकं गीतं गायामः। एकं गीतं गायामः। अस्तु। प्रदेशविमलं परिवृत आपदविपिनं नेपियन् जार्जस् स्यन्दनिकाविदवलयं धारावाल्वासि क्षेत्रम् इदं रक्षित कैम्बल् क्षेत्रम् खगमृगसरीसृपक्षेत्रम् वृक्षसमावृत उपवनं वनसारण्यकावृतम् आकेटकाननं रम्यम् इदं नुरुम्बा वनराजी क्षेत्रम् इदं रक्षित कैम्बल् क्षेत्रम् विभूषित परिसरं पुष्पित वनस्पति उद्यानं बहुविध कुसुम मनोहरं विश्वविख्यात तरुवनम् इदं पर्वत एनन् क्षेत्रम् इदं रक्षित